अन्यवृत्तितया उपस्थितस्य रटितत्व असंसर्गस्य रटितभेदस्य च रंगे यद्यपि असंसर्गः वर्तते कथमिति चेत् रटितत्व असंसर्गः रजतभेदश्च वस्तुतः रंगे वर्तते। रटितत्व असंसर्गस्य रटितभेदस्य च असंसर्गः रंगे नास्ति। रंगे विद्यमानम् असंसर्गं यदि गृह्णीयात् तर्हि अन्यथाख्यातिः भवेत्। अतः रंगे रजतभेदस्य रटितत्व असंसर्गस्य च असंसर्ग आग्रहः वर्तते इति कृत्वा सः प्रवृत्तिप्रतिबन्धकः इति त्वया उक्तत्वात् रंगे रटितार्थिनः प्रवृत्तिः न स्यात् इत्यभिप्रायेण असंसर्गाग्रहात् निवृत्तिप्रसङ्गात् इत्युक्तं। प्रवृत्तिभावप्रसङ्गात् इति तस्य अर्थः। तत्र शङ्का रंगे रजतभेदस्य रटितत्व असंसर्गस्य च असंसर्गः यदि गृह्यते तदानीम् अन्यथाख्यातिः भवेत्। कुतः रंगे रटितभेदस्य असंसर्गो नास्ति, रटितभेदस्य संसर्गे एव वर्तते। अतः अविद्यमानम् असंसर्गं यदि गृह्णीयात् रंगे तदानीम् अन्यथाख्यातिर्भवेत् इति कृत्वा असंसर्ग आग्रहः अस्ति इति प्रवृत्तिभावप्रसङ्गः इति। तदनन्तरं तत्र प्रवृत्तिभावः इष्ट एव इत्यभिप्रायेण शङ्कते रजते रटितभेद असंसर्गस्य असंसर्गाग्रहात् निवृत्तिः इति चेत् अत्र असंसर्गपदत्रयं प्रयुक्तमस्ति। रजतभेद असंसर्गः नाम रजतभेद अभावः, तस्य यः असंसर्गः अभावः, तस्य यो अभावः तदग्रहादित्यर्थः। अत्र रजतभेद असंसर्गस्य असंसर्गः रटितत्वे पर्यवस्यति। तादृश रटितत्वस्य ग्रहः रजते नास्ति। कुतः? रजते रङ्गभ्रमसत्वात्। अतः रजते पूर्वोक्त रजतभेद असंसर्गस्य असंसर्गः यत् रटितत्वं तस्य आग्रहः अस्ति इति कृत्वा निवृत्तिः प्रवृत्तिभावः इष्ट एव। रटितत्वग्रहे एव किल प्रवृत्तिर्भवति। अतः आग्रहात् प्रवृत्तिभावः इष्ट एव इति चेत् न। भेदासंसर्गासंसर्गस्य भेदसंसर्गरूपत्वेन इदानीं रजतभेद असंसर्गस्य असंसर्गः रजतभेद संसर्गरूपः। रजतभेद असंसर्गस्य असंसर्गः रजतभेद संसर्गरूपः। रजतभेद संसर्ग असंसर्गाग्रहात् रंगे निवृत्तिप्रसङ्गात्। रंगे तावत् रजतभेद संसर्गः वर्तते इति कृत्वा संसर्गस्य असंसर्गः नास्ति। एवञ्च रजतभेदसंसर्गस्य यः असंसर्गः नाम रजतभेद संसर्ग अभावः तद्ग्रहात् रंगे निवृत्तिप्रसङ्गात्। कथं भोः रजतभेद संसर्गः रंगे वर्तते किल, संसर्गस्य संसर्गः कुतो न गृह्यते इति चेत् रजतभेद संसर्गस्य असंसर्गः रंगे नास्ति इति कृत्वा असंसर्गं यदि गृह्णीयात् तर्हि अन्यथाख्यातिर्भवेत्। अतः अन्यथाख्यातिभीत्या रजतभेदसंसर्ग असंसर्गस्य ग्रहो नास्ति इति वक्तव्यं। तादृशग्रह एव प्रवृत्तिहेतुः। तादृशग्रहाभावात् निवृत्तिप्रसङ्गात् रटितार्थिनः प्रवृत्तिभावप्रसङ्गात् इत्यर्थः।
रजतवृत्तितया उपस्थिते भेदे रजतभेदेन सह भेदाग्रहः प्रवृत्तिप्रतिबन्धकः एवं रङ्गे निवृत्तावपि इति चेत् तदुपरि शङ्कते तत्र रजते वर्तमानतया कश्चन भेदः उपस्थितः रजतवृत्तितया उपस्थितो यो भेदः सः भेदः घटादिभेदो भवति रजते तावत् रजतभेदो नास्ति रजते घटादिभेदः वर्तते रजतवृत्तितया उपस्थिते घटादिभेदे रजतभेदेन सह भेदग्रहो नास्ति एवञ्च रजतवृत्तितया उपस्थितः यः घटादिभेदः तस्य रजतभेदेन सह भेदः यद्यपि वर्तते घटभेदः अन्यः रजतभेदो अन्यः अथापि रजतभेदेन सह घटादिभेदे विद्यमानोऽपि भेदः दोषान् न भासते इति भेदः यत्कार्यं करोति तत्कार्यं रजतवृत्तितया उपस्थितः घटादिभेदोऽपि करोति इति कृत्वा स एव रजते प्रवृत्तिप्रतिबन्धकः इति आशङ्कितुः अभिप्रायः तथा च रजतवृत्तितया उपस्थिते घटादिभेदे रजतभेदस्य सत्त्वेपि दोषवशात् रजतभेदः न गृह्यते घटादिभेदः रजतभेदस्य भिन्नः इति तस्य ज्ञानं नास्ति तथा च रजतभेदः यत् कार्यं करोति प्रवृत्तिप्रतिबन्धरूपं कार्यं करोति तत्कार्यं रजतवृत्तितया उपस्थितः घटादिभेदोऽपि करोति इति तादृशभेदाग्रहः प्रवृत्तिप्रतिबन्धकः एवं रङ्गे निवृत्तावपि इति रङ्गे निवृत्तावपि एवमेव उपादानं कर्तव्यं रङ्गवृत्तितया उपस्थिते भेदे रङ्गभेदेन सह भेदाग्रहः निवृत्तिप्रतिबन्धकः इति तत्र वर्ति एतावान् परिश्रमः भवता स्वीकृतश्चेदपि शब्दाभासात् यत्र रङ्गरजतयोः उपस्थितिर्भवति तादृशस्तरे युगपत् प्रवृत्तिनिवृत्त्योः आपत्तिः परिहर्तुं न शक्यते कुतः प्रवृत्तिनिवृत्तिविषयनिष्ठभेदयोः रजतभेदेन रङ्गभेदेन च भेदाग्रहः वक्तव्यः तत्र प्रवृत्तिनिवृत्तिविषयनिवृत्तिभेदयोः प्रवृत्तिनिवृत्तिविषयनिष्ठभेदयोः रजतरङ्गभेदयोश्च शब्दात् अनुपस्थित्या तत्र एतादृशनिर्वाहः भवता शब्दाभासात् रङ्गरजतयोः ज्ञानकाले एतादृशप्रवृत्तिनिवृत्ति आपादनपरिहारक्रमः तत्र न सङ्गच्छते कुत इत्युक्ते प्रवृत्तिनिवृत्तिविषयनिष्ठभेदयोः रजतरङ्गभेदयोश्च शब्दात् अनुपस्थितत्वात् इति एवं अन्ये तु प्राभाकर एकदेशिनः उक्तस्थले युगवत्प्रवृत्तिनिवृत्ति वारणार्थं प्रकारान्तरं वदन्ति तं प्रकारमिदानीम् अनुवदति अपरे तु पूर्ववर्तिनिष्ठतया ज्ञाते भेदे इष्टानिष्टप्रतियोगिकत्व अभावग्रहात् प्रवृत्तिनिवृत्ति अत्र पुरोवृत्ति रङ्गं रजतञ्च भवति अत्र पुरोवृत्ति रङ्गरजतनिष्ठतया ज्ञातः यावान् भेदः वर्तते रङ्गनिष्ठतया यः भेदः रङ्गे तावत् रङ्गेतरसकलपदार्थभेदः वर्तते एवं रजतेतरसकलपदार्थभेदः वर्तते अतः पुरोवृत्तिरङ्गरजतनिष्ठतया ज्ञातेषु भेदेषु इष्टानिष्टप्रतियोगित्व अभावग्रहात् इष्टप्रतियोगिकत्व अभावग्रहात् प्रवृत्तिनिवृत्ति इदानीं रङ्गे
यद्यपि रजतभेदः वर्तते तथापि रङ्गे विद्यमाने रजतभेदे रजतप्रतियोगिकत्वं न गृह्णाति अयं भेदः रजतप्रतियोगिकः इति न गृह्णाति। यदि रजतप्रतियोगिकः रङ्गनिष्ठः भेदः इति गृह्णीयात् तदानीं न निवर्तेत, न रजतार्थे न प्रवर्तेत। अतः रङ्गनिष्ठे भेदे यद्यपि रजतभेदः वर्तते विद्यमानेपि भेदे रजतप्रतियोगिकत्वं न गृह्णाति। अतः रजतार्थी न प्रवर्तते। एवं रङ्गनिष्ठे रजतनिष्ठे रङ्गभेदे अनिष्टरङ्गप्रतियोगिकत्वं न गृह्णाति। अतः न निवर्तते इति युगपति प्रवृत्तिनिवृत्ति न भवतः इति। पुरोवर्तिनिष्ठतया ज्ञाते यावति भेदे इष्टानिष्टप्रतियोगिकत्व अभावग्रहात् प्रवृत्तिनिवृत्ति भवतः। इदानीं रङ्गनिष्ठे रजतभेदे रजतप्रतियोगिकत्वं यतः न गृह्णाति अतः प्रवर्तते। एवं रजतनिष्ठे रङ्गभेदे रङ्गप्रतियोगिकत्वं यतः न गृह्णाति अतः निवर्तते इति प्रवृत्तिनिवृत्त्योः कारणं पुरोवर्तिनिष्ठभेदे इष्टानिष्टप्रतियोगिकत्व अभावग्रहः कारणं, प्रतियोगित्व अभावग्रहः कारणम् इति। रङ्गनिष्ठः भेदः रजतप्रतियोगिकत्वाभाववान् इति ज्ञानं प्रवृत्तिं प्रति कारणम्। रजतनिष्ठः भेदः रङ्गप्रतियोगिकत्वाभाववान् इत्याकारकज्ञानं निवृत्तिं प्रति कारणम् इति स्वीकुर्मः। तथा हि रङ्गे रजतभेदः सन्नपि दोषान् न भासते, दोषात् न भासते, किन्तु अन्यस्मात् भासते। नाम अन्यस्मात् घटपटादितः भेदः भासते। एवञ्च रङ्गे विद्यमाने रजतभेदे घटपटादिप्रतियोगिकत्वमेव गृह्णाति, रजतप्रतियोगिकत्वं न गृह्णाति इति तात्पर्यम्। अन्यस्मात् भासते एव। तथा च रङ्गवृत्तितया ज्ञाते भेदे रजतप्रतियोगिकत्व अभावग्रहात् रङ्गे प्रवृत्तिर्भवति। इदं तु ज्ञानं रजतप्रतियोगिकत्व अभावग्रहः यथार्थ एव। रङ्गवृत्तिभेदे रजतप्रतियोगिकत्वं वर्तते, रजतप्रतियोगिकत्व अभावः। रङ्गवृत्तितया ज्ञाते भेदे रजतप्रतियोगिकत्व अभावग्रहः यथार्थ एव। एवञ्च अभावग्रहात् यथार्थादेव रङ्गे प्रवृत्तिः भवति। रङ्गे रजतत्वप्रकारक प्रवृत्तिः भवति इत्यर्थः। रङ्गप्रतियोगिकत्वाभावः सन्नपि दोषान् न भासते। एवञ्च रङ्गवृत्तितया ज्ञाते भेदे रजतप्रतियोगिकत्व अभावः वस्तुतः वर्तते। एवञ्च रङ्गवृत्तितया यं भेदम् अयं जानाति घटादिभेदं जानाति, तादृशभेदे रजतप्रतियोगिकत्वाभावः अस्ति इति कृत्वा तादृश अभावग्रहः यथार्थ एव भवति। यथार्थादेव रङ्गे प्रवृत्तिर्जायते। एवं रङ्गप्रतियोगिकत्वाभावः सन्नपि अत्र रङ्गवृत्तितया ज्ञाते घटादिभेदे यथा वा रजतप्रतियोगिकत्वाभावः अस्ति तथा रङ्गप्रतियोगिकत्वाभावोऽपि अस्ति। रङ्गप्रतियोगिकत्वाभावः सन्नपि दोषात् न भासते इति तत्र न निवर्तते। एवञ्च प्रवृत्तिमात्रं भवति, निवृत्तिर्न भवति। एवं रजतनिष्ठतया उपस्थिते भेदे घटादिभेदे रङ्गप्रतियोगिकत्वाभावग्रहः यथार्थ एव भवति। तादृश यथार्थात् रजते निवर्तते।
तत्र रजतनिष्ठतया उपस्थिते घटादिभेदे रजतप्रतियोगिकत्व अभावः सन्नपि दोषान् न भासते, अतः न गृह्यते इति प्रवृत्तिः न भवति। तथा च पूर्वोक्तरीत्या युगपते प्रवृत्तिनिवृत्ति वारयितुं शक्यते इति अभिप्रायः। एवञ्च किमागतमिति चेत् पूर्ववृत्तिनिष्ठतया गृहीते भेदे इष्टानिष्टप्रतियोगिकत्व अभावग्रहात् प्रवृत्तिनिवृत्ति इति उक्तम्। अतः पूर्ववृत्ति रङ्गनिष्ठतया गृहीते घटादिभेदे रजतप्रतियोगिकत्व अभावग्रहात् प्रवृत्तिर्जायते। एवं पूर्ववृत्ति रङ्गनिष्ठे घटादिभेदे रङ्गप्रतियोगिकत्व अभावग्रहात् निवृत्तिर्जायते, अतः युगपत् प्रवृत्तिनिवृत्ति न भवतः इति। न च रङ्गवृत्तिभेदत्वं रजतभेदेऽप्यस्ति इति तेन रूपेण सोऽपि भासते सामान्यबुद्धेः सर्वविशेषविषयत्वात्। तथा च रजतभेदे तत्प्रतियोगिकत्वाभावग्रहे अन्यथाख्यातिरिति वाच्यम्। अत्र शङ्कते भवता किमुक्तं, पूर्ववर्तिनिष्ठतया ज्ञाते भेदे इष्टप्रतियोगिकत्वाभावग्रहात् प्रवृत्तिः इति उक्तम्। अत्र पूर्ववृत्ति रङ्गनिष्ठतया ज्ञाते भेदे घटादिभेदे रजतप्रतियोगिकत्वाभावः यद्यपि वर्तते तद्ग्रहः यथार्थः, तादृश यथार्थात् प्रवृत्तिः इति वक्तुं शक्यते। परन्तु पूर्ववृत्तिरङ्गे यथा वा घटादिभेदः वर्तते तथा रजतभेदोऽपि वर्तते किल। एवञ्च रङ्गवृत्तिभेदत्वं रजतभेदेपि अस्ति। रजतभेदे तु रजतप्रतियोगिकत्वम् अस्ति एव, अतः रजतप्रतियोगिकत्व अभावग्रहः न भवति। यदि रजतप्रतियोगिकत्व अभावग्रहः स्यात् तर्हि अन्यथाख्यातिर्भवेत्। एवञ्च रजतभेदे रजतप्रतियोगिकत्व अभावस्य असत्वात् असतः रजतप्रतियोगिकत्वाभावस्य ग्रहे अन्यथाख्यातिर्भवेत्। अतः रजतप्रतियोगिकत्वमेव गृह्यते इति वक्तव्यं। तर्हि रजतप्रतियोगिकत्वाभावग्रहो नास्ति इति कथं वा प्रवृत्तिः भवितुमर्हति इति शङ्का। न च रङ्गवृत्तिभेदत्वं रजतभेदेपि अस्ति इति तेन रूपेण, नाम रङ्गवृत्तिभेदत्वेन रूपेण रजतभेदोऽपि भासते सामान्यबुद्धेः सर्वविशेषविषयकत्वात्। घटत्वेन रूपेण यत् ज्ञानं भवति तत् घटत्वास्य सकलघटविषयकं भवति। एवं रङ्गवृत्तिभेदत्वेन यत् ज्ञानं भवति तत् रङ्गवृत्तिभेदत्वास्य रजतभेदविषयकमपि भवति इति वक्तव्यं। तथा च रजतभेदेपि तत्प्रतियोगिकत्व अभावग्रहे रजतप्रतियोगिकत्वाभावः यदि गृह्येत तदा अन्यथाख्यातिः स्यात्। अतः तत्प्रतियोगिकत्वाभावग्रहः नास्ति इति कथं प्रवृत्तिः स्यात् इति शङ्का। तत्र वदति प्रत्यासत्तावपि रङ्गवृत्तिभेदत्वेन रजतभेदस्य दोषेण अग्रहात्। यद्यपि रङ्गवृत्तिभेदत्वं रजतभेदेपि अस्ति, अथापि रङ्गवृत्तिभेदत्वेन रजतभेदः न गृह्यते, दोषः अस्ति। अतः भ्रमस्य हेतुभूतः दोषः रजतभेदे रङ्गवृत्तिभेदत्वेन ग्रहणं प्रतिबध्नाति। तथा च रङ्गवृत्तिभेदत्वेन रजतभेदो न गृह्यते चेत् अन्ये घटादिभेदा एव गृह्यन्ते, तेषु च रजतप्रतियोगिकत्वाभावः अस्ति इति तद्ग्रहः न अन्यथाख्यातिरूपः भवति। एवञ्च तद्ग्रहः प्रवृत्तिं प्रति हेतुः इत्युक्ते न कोऽपि दोषः इति प्राभाकराणाम् आशयः। एवञ्च प्रथमतः एवं वक्तव्यं,
पुरोवृत्तिनिष्ठतया ज्ञाते भेदे इष्टप्रतियोगित्वाभावग्रहः प्रतिबन्धकः। अत्र पुरोवृत्तिनिष्ठतया ज्ञातः भेदः घटादिभेदः, तत्र रडितप्रतियोगित्वाभावः वर्तते, तद्ग्रहः यथार्थो भवति, तस्मात् प्रवृत्तिः जायते इति तस्य अभिप्रायः पूर्वमासीत्। तत्र मध्ये पुरोवृत्ति रङ्गनिष्ठत्वं घटादिभेदे यथा अस्ति तथा रडितभेदेपि अस्ति इति तत्र रडितप्रतियोगित्वाभावग्रहः अन्यथा ख्यातिः स्यात् इति मध्ये अवान्तरशङ्का कृता। तत्र समाधानं तु रङ्गवृत्तिभेदत्वस्य रडितभेदे सत्त्वेपि तत्र रङ्गवृत्तिभेदत्वेन रडितभेदः न गृह्यते, किन्तु अन्यमेव घटादिभेदः एव गृह्यते। अत एव पुरोवृत्तिनिष्ठतया गृहीते भेदे रडितप्रतियोगित्वाभावग्रहः प्रवृत्तिं प्रति कारणमित्युक्ते न कोऽपि दोषः भवति इति एतावत्पर्यन्तम् आक्षेपः। तत्र ब्रूते मैवम् इदं रडितमिति ज्ञानम् अन्वयव्यतिरेकाभ्यां प्रवर्तकमिति अनुभवसिद्धम्। इदानीं सत्यरडितस्थले पश्यामः, सत्यरडितस्थले इदं रडितमित्याकारकं ज्ञानमेव प्रवृत्तिं प्रति हेतुः इति अनुभवसिद्धम्। एवञ्च भ्रमस्थलेपि इदं रडितमित्याकारकं ज्ञानमेव प्रवर्तकमिति वक्तव्यम्। तदेव तच्च सत्यस्थले तच्च ज्ञानम् एकमेव ज्ञानं वा ज्ञानद्वयं वा इति विवादः। सत्यस्थले तावत् इदं रडितमित्याकारकम् एकमेव ज्ञानं प्रवृत्तिं प्रति हेतुः, असत्यस्थले इदमिति एकं ज्ञानं रडितमिति अन्यज्ञानमिति ज्ञानद्वयमिति केचित्, असत्यस्थले अपि इदं रडितमिति एकमेव ज्ञानमिति केचित्, तत्रैव विवादो वर्तते। एवञ्च इदं रडितमित्याकारकं ज्ञानं प्रवृत्तिं प्रति हेतुः इत्येतत् उभयवादिसिद्धं। तत्र सत्यस्थले विशिष्टज्ञानं नाम इदमर्थविशेषक रडितत्वप्रकारकम् एकं विशिष्टज्ञानम्, अन्यत्र नाम असत्यस्थले रङ्गे रडितब्रह्मस्थले इदमिति एकं ज्ञानं रडितमिति एकं ज्ञानमिति ज्ञानद्वयम्, अथवा तदभावोचित तत्प्रकारकम् एकमेव ज्ञानम् इति तत्र विवादो अस्ति। तत्र तज्ज्ञानं न प्रवर्तकमिति अनुभवबाधितम्। एवं स्थिते असत्यस्थले विशिष्टज्ञानं न प्रवर्तकमिति भवता वक्तुं न शक्यते। ज्ञानद्वयमेव प्रवर्तकं, विशिष्टज्ञानं न प्रवर्तकमिति भवता वक्तुं न शक्यते। तत् अनुभवबाधितं। विशिष्टज्ञानादेव प्रवृत्तिर्भवति इति यः अनुभवः तादृश अनुभवबाधितं तद्भवति। भवतु असत्यस्थले विशिष्टज्ञानं प्रवर्तकमिति स्वीकुर्मः, ज्ञानद्वयमपि प्रवर्तकं भवतु इति चेत् तदपि हेतुः इत्यपि न, ज्ञानद्वयमपि हेतुः इत्यपि न, तस्य सत्यस्थले असिद्धत्वात्। सत्यस्थले विशिष्टज्ञानम् एकमेव प्रवर्तकमिति दृष्टम्, अतः सत्यस्थले असिद्धत्वात् ज्ञानद्वयं प्रवर्तकमिति वक्तुं न शक्यते। विशिष्टज्ञानापेक्षया गुरुत्वात् किञ्च विशिष्टमेकं ज्ञानं प्रवर्तकमिति कथनापेक्षया विषकलितं ज्ञानद्वयं कारणमिति उक्ते गौरवञ्च भवति। शब्दाभासा प्रवृत्तौ भेदादिज्ञान अभावाच्च यत्र शब्दाभासात् प्रवृत्तिः जायते तादृशस्थले भेदाग्रहात् प्रवृत्तिः इत्यादिकं वक्तुं न शक्यते। तस्मात् सत्यस्थले यथा विशिष्टज्ञानं प्रवर्तकं तथा असत्यस्थलेपि विशिष्टज्ञानमेव प्रवर्तकं, न तु भेदाग्रहविशिष्टं ज्ञानद्वयम् इति एतावता पर्यवसितम्। एवं निवृत्तावपि विशिष्टं ज्ञानमेव निवर्तकं न तु ज्ञानद्वयम् इति एतावता आसीत्। पुनरपि
प्राभाकराः शङ्कन्ते। अन्ये तु इष्टवृत्तितया गृह्यमाणः अनिष्टवृत्तितया च अगृह्यमाणो धर्मः स्वाश्रयप्रवर्तकः इति। प्रवृत्तिं प्रति इष्टं रजतादि इष्टरजतादिवृत्तितया गृह्यमाणः धर्मः अनिष्टवृत्तितया च अगृह्यमाणः अनिष्टरङ्गादिवृत्तितया अगृह्यमाणस्य धर्मः स्वाश्रये प्रवृत्तिहेतुः। स धर्मः कः इत्युक्ते रजते रजतत्वम्। रजतम् इष्टम्, अतः इष्टरजतवृत्तितया गृह्यमाणः धर्मः रजतत्वम्। सः रजतत्वरूपो धर्मः गृह्यमाणः सन् रजतत्वाश्रये प्रवृत्तिं जनयति। एवम् अनिष्टे रङ्गे विद्यमानः धर्मः कः धर्मः इत्युक्ते रजतसादृश्यं। रजते तु रजतत्वमस्ति, रङ्गे तु रजतसादृश्यमस्ति। अतः रजतसादृश्यरूपो धर्मः स्वाश्रये रङ्गे प्रवृत्तिं जनयति। एवं निवृत्तावपि नाम अनिष्टवृत्तितया गृह्यमाणः इष्टवृत्तितया च अगृह्यमाणो धर्मः स्वाश्रयात् निवर्तयति इति यावत्। स च धर्मः रङ्गे रङ्गत्वम्। रङ्गत्वं तावत् अनिष्टरङ्गवृत्तितया गृह्यमाणो भवति, इष्टरजतवृत्तितया अगृह्यमाणो भवति। सः धर्मः स्वाश्रये रङ्गे रजतार्थिनः प्रवृत्तिं प्रतिबध्नाति, रजतार्थिनः निवृत्तिं जनयति इति यावत्। तथा च युगपत्प्रवृत्तिनिवृत्तिः न भवतः। एवं निवृत्तावपि न युगपत्प्रवृत्तिनिवृत्तिः इति। यदा गृह्यते तदानीं भवितुमर्हति इति। भवता तु प्रत्येकभ्रमस्थले इदं समाधानं वक्तुं शक्यते। यत्र रङ्गं रजततया भ्राम्यति अथवा रजतं रङ्गतया भ्राम्यति तादृशस्थले अयं निर्वाहः भवितुमर्हति। यत्र तु रङ्गरजतयोः रजतरङ्गे इति समूहालम्बनभ्रमः भवति तादृशस्थले तु इष्टवृत्तितया गृह्यमाणः धर्मः रजतत्वरूपो धर्मः, अनिष्टवृत्तितया च इष्टवृत्तितया गृह्यमाणः अनिष्टवृत्तितया च अगृह्यमाणः धर्मः रजतत्वम्। एवम् अनिष्टवृत्तितया गृह्यमाणः इष्टवृत्तितया च अगृह्यमाणो धर्मः रङ्गत्वम्। रजतत्वाभ्यां स्वाश्रयात् प्रवृत्तिनिवृत्तिद्वयस्यापि सम्भवात् युगपत्प्रवृत्तिनिवृत्तिः भवतः इति शङ्का तथैव तिष्ठते। तदेव वदति। एवं हि इमे रङ्गरजते इति शब्दाभासात् रङ्गरजतयोः प्रवृत्तिनिवृत्ति न स्यातां रजतवृत्तिधर्मस्य च रङ्गे रङ्गवृत्तिधर्मस्य च रजते शब्दादनुपस्थितेः। पूर्वोक्तरीत्या युगपत् इमे रङ्गरजते इति समूहानुस्थने प्रवृत्तिनिवृत्तिः स्यातामिति एको दोषः वर्तते एव। तस्मिन् दोषे सत्येव दोषान्तरं वदति। इमे रङ्गरजते इति शब्दात् यत्र रङ्गरजतयोः उपस्थितिर्भवति तत्र रजतवृत्तिधर्मस्य वा रजतवृत्तिधर्मस्य रङ्गे रङ्गवृत्तिधर्मस्य रजते च शब्दात् अनुपस्थितेः इष्टवृत्तितया गृह्यमाणः अनिष्टवृत्तितया च अगृह्यमाणः इति निर्वाहः तत्र न सम्भवति इति। न च शब्दानन्तरं प्रत्यक्षेण तयोरुपस्थितिः। शब्दाभासश्रवणानन्तरं प्रत्यक्षेण रङ्गत्वरजतत्वयोः उपस्थितिर्भवति इति वदामः इति चेत् न। अनन्यतासितशब्दानुविधानात् तत्र प्रत्यक्षं नास्ति, शब्दश्रवणमेव वर्तते इति कृत्वा प्रत्यक्षेण तयोर्धर्मयोः उपस्थितिः इति वक्तुं
न शक्यते। अतः इदं प्राभाकर एकदेशमतं खण्डितम्। इत उपरि पुनः शङ्कते इमे रजतरङ्गे इति स्वकीयं यथार्थज्ञानम् अनादृत्य तत्रैव इमे रङ्गरडित इति प्रतारकवाक्ये कश्चन वञ्चकः किं वदति, वस्तुतः इमे रडितरङ्गे इति जानाति, इमे रडितरङ्गे इति जानन्नपि परं वञ्चयितुम् इमे रङ्गरडिते इति वाक्यं प्रयुङ्क्ते। तादृशवाक्यश्रोतुः वक्तरि विश्वासः वर्तते। तादृशविश्वासवशात् प्रवृत्तिनिवृत्तिदर्शनाच्च, प्रवृत्तिनिवृत्त्योः उभयोरपि दर्शनात् भवदुक्तनिर्वाहः तत्र न सम्भवति इति। इतरे तु रडिते रडितत्वं न गृह्यते दोषात्, तथा च रडितवृत्तितया यावदुपस्थितधर्मस्य रडितत्वेन भेदग्रहः न प्रवर्तते, रङ्गवृत्तितया उपस्थितस्य च कस्यचित् धर्मस्य रडितत्वेन भेदाग्रहात् रङ्गे प्रवर्तते, एवं निवृत्तावपि इति वदन्ति। अत्र रजते भ्रमस्थले रजते वस्तुतः रडितत्वम् अस्ति, रजते विद्यमानमपि रडितत्वं दोषात् न ज्ञायते, दोषवशात् न ज्ञायते। तथा च रजतवृत्तितया उपस्थितस्य धर्मस्य इत्युक्ते रजतत्वं यतः दोषात् रजते न गृह्यते, अतः रजतवृत्तितया उपस्थितः धर्मः रजतत्वं न भवति, रजतत्वात् अतिरिक्तो धर्म एव भवेत्। एवञ्च रजतवृत्तितया यावदुपस्थितधर्मस्य रजतत्वेन भेदाग्रहात् न प्रवर्तते। इतरे तु रजते रजतत्वं न गृह्यते दोषात्, तथा च यदा रजते रजतत्वं दोषान् न गृह्यते तस्यां दशायां रजतवृत्तितया उपस्थितो धर्मः रजतत्वं न भवति, दोषात् रजतत्वस्य आग्रहात्, किन्तु रजतवृत्तितया उपस्थितो धर्मः घटत्वादिरेव भवितुमर्हति अथवा रङ्गत्वादिकं भवितुमर्हति। तत्र रजतत्वेन भेदग्रहात् घटत्वादौ रजतत्वापेक्षया भेदः गृह्यते, तथा च रजतवृत्तितया गृह्यमाणे घटत्वादौ रजतत्वेन भेदग्रहः वर्तते। अतः अयं धर्मः रजतत्वभिन्नः इति ज्ञाने सति तादृशधर्मज्ञानवशात् प्रवृत्तिः न भवति। कुत इत्युक्ते रजतत्वज्ञानमेव किल प्रवर्तकं भवति, अतः रजतत्व अतिरिक्तधर्मः अयम् इति यदि जानाति, रजते विद्यमानतया गृह्यमाणो धर्मः रजतत्वात् अतिरिक्तः इति यदि जानाति, तदा कथं वा तज्ज्ञानात् प्रवृत्तिर्भवितुमर्हति। तथा च रजतवृत्तितया दोषात् रजतत्वे अगृहीते सति अन्यस्मिन् धर्मे रजतवृत्तितया गृहीते सति तस्मिंश्च धर्मे रजतत्वात् भेदग्रहे सति प्रवृत्तिर्न जायते। एवमेव रङ्गवृत्तितया दोषवशात् रङ्गे रङ्गत्वं न गृह्यते, अतः रङ्गवृत्तितया उपस्थितो धर्मः रङ्गत्वात् अन्यो धर्मः। तत्र च रजतत्वेन भेदाग्रहात् रजतत्वेन साकं भेदः न गृह्यते इति कृत्वा तत्र रङ्गे प्रवर्तते, रजतार्थी प्रवर्तते इति। तदेव रङ्गवृत्तितया उपस्थितस्य च कस्यचित् धर्मस्य रङ्गत्वस्य रजतत्वेन भेदाग्रहात् रङ्गे प्रवर्तते, एवं निवृत्तावपि इति वदन्ति।
निवृत्तावपि नाम रजतवृत्तितया उपस्थितस्य कस्यचित् धर्मस्य तदानीं रङ्गत्वेन समं भेदग्रहः इति रजते एव रङ्गत्वप्रकारेण निवर्तते इति अभिप्रायः। यथा तव अभेदग्रहेपि मानान्तरात् भेदग्रहः प्रतिबन्धकः यथा पीतशङ्खः इति भ्रमकाले पीताभिन्नशङ्खः इति पीताभेदग्रहे सत्यपि न शङ्खे पीतत्वप्रकारकप्रवृत्तिः भवति, पीतभेद अनुमित्या प्रतिबन्धात् इत्युच्यते। एवं तथा रजते रजतभेद आग्रहेपि रजतनिष्ठतया उपस्थितस्य रजतत्वेन समं भेदग्रहः प्रवृत्तिप्रतिबन्धकः इति अस्माभिरुच्यते। एतावता किं पर्यवसितमिति चेत् रजते कदाचित् प्रवृत्तिर्भवति, कदाचित् प्रवृत्तिर्न भवति। रजते विद्यमाने रजतत्वे रजतत्व अभेदः यदि गृह्यते तदानीं प्रवृत्तिर्जायते। रजतवृत्तितया ज्ञायमाने धर्मे दोषवशात् रजतत्व आग्रहकाले रजतत्वात् भेदज्ञानं यदि वर्तते तदानीं न प्रवर्तते इति पर्यवसन्नम्। तत्र एतन्मतमपि दूषयति तन्ना इत्यादिना। एतदपेक्षया विशिष्टज्ञानस्य लघुत्वेन अन्वयव्यतिरेकाभ्यां च हेतुत्वात्। एतावान् परिश्रमः किमर्थः? लाघवात् विशिष्टज्ञानमेव प्रवृत्तिं प्रति हेतुः इत्येव उच्यताम्। रजतत्वप्रकारकं किञ्चित् विशेष्यकं ज्ञानमेव प्रवृत्तिं प्रति हेतुः इति लाघवात् वक्तुं शक्यते। एतदपेक्षया बुद्धेः प्रयासात् गौरवमपि भवति भवदुक्तनिर्वाहे। एतदपेक्षया विशिष्टज्ञानस्य लघुत्वेन अन्वयव्यतिरेकाभ्यां च विशिष्टज्ञानसत्त्वे प्रवृत्तिः विशिष्टज्ञानाभावे प्रवृत्तिभावः इति अन्वयव्यतिरेकाभ्यां च विशिष्टज्ञानस्य प्रवृत्तिहेतुत्वकल्पनमेव उचितं, न तु पूर्वोक्तरीत्या रजतवृत्तितया उपस्थिते धर्मे रजतत्वभेदग्रहः प्रवृत्तिं प्रति कारणं, रङ्गवृत्तितया उपस्थिते धर्मे रङ्गत्वभेदग्रहः निवृत्तिं प्रति कारणमिति अयं निर्वाहः अनुचितः इति। न च हेत्वभावः प्रत्यभिज्ञानवत् संस्कारेन्द्रियाभ्यां विशिष्टधीसम्भवात्। तत्र शङ्का, सत्यरहितस्थले प्रवृत्तिः विशिष्टज्ञानात् भवति इति कुतः वदामः इति चेत् इदं रजतमित्याकारकविशिष्टज्ञानं प्रति कारणं तत्र वर्तते। सन्निकर्षः इदं रजतमित्याकारकविशिष्टप्रत्यक्षं प्रति चक्षुरेन्द्रियसन्निकर्षः कारणं। तत्र पुरोवृत्तिपदार्थेन साकमपि चक्षुरेन्द्रियसन्निकर्षः वर्तते, रजतत्वेपि चक्षुरेन्द्रियसन्निकर्षः वर्तते, संयुक्तसमवायरूपः सन्निकर्षः वर्तते। अतः विशेष्ये विशेषणे उभयत्र च इन्द्रियसन्निकर्षसत्वात् सत्यरजतस्थले इदं रजतमिति विशिष्टज्ञानं स्वीक्रियते। यत्र तु शुक्तौ रजतज्ञानं जायते तत्र विशेष्य शुक्त्या साकं चक्षुस्सन्निकर्षः वर्तते, विशेषणेन रजतत्वेन साकं सन्निकर्षो नास्ति। रजतत्वं तु आपणस्थरजते वर्तते, तत्र चक्षुस्संयुक्तसमवायः नास्ति। चक्षुस्संयुक्तः शुक्तिरेव, तत्समवायः आपणस्थरजतत्वे नास्ति इति कृत्वा इन्द्रियसन्निकर्षः रजतत्वेन साकं नास्ति। अतः रजतत्वप्रकारकं शुक्तिविशेष्यकं प्रत्यक्षं विशिष्टज्ञानरूपं सन्निकर्षाभावात् कथं भवितुमर्हति इति शङ्का। न च हेत्वभावः नाम ब्रह्मस्थले विशिष्टज्ञानं प्रति कारणीभूतः सन्निकर्षः नास्ति, अतः कथं विशिष्टज्ञानं भवितुमर्हति इति। तत्र समाधानं वदति, प्रत्यभिज्ञानवत् संस्कारेन्द्रियाभ्यां
विशिष्टधी सम्भवात्। यथा सोऽयं देवदत्तः इति प्रतिविज्ञा वर्तते, तत्र देवदत्तेन साकम् इन्द्रियसन्निकर्षः वर्तते। इदानीं देवदत्ते विद्यमानः यः सः इति उल्लिख्यमानः तत्तारूपो धर्मः, तद्देशे तत्कालवृत्तित्वरूपो धर्मः, तेन साकम् इन्द्रियसन्निकर्षो नास्ति। एवञ्च तत्ता इदन्त एतद्धर्मद्वयविशिष्ट देवदत्तविषयकं सोऽयम् इत्याकारकं ज्ञानं कथं भवति इति चेत् तत्र इदमंशे सन्निकर्षः वर्तते, तत्तांशे तु संस्कारः वर्तते। अतः पूर्वानुभवजन्य संस्कार इन्द्रियाभ्यां सोऽयम् इत्याकारकं विशिष्टज्ञानं प्रतिविज्ञारूपं विशिष्टज्ञानं यथा जायते, तद्वत् शुक्तौ रजतभ्रमस्थलेपि शुक्तौ इन्द्रियसन्निकर्षः वर्तते, रजतत्वांशे संस्कारः वर्तते। पूर्वम् आपणे अनुभूतं यत् रजतत्वं तज्जन्यसंस्कारः इदानीम् अस्ति। अतः संस्कार इन्द्रियाभ्याम् उभाभ्यां मिलित्वा इदं रजतमित्याकारकं विशिष्टज्ञानम् उत्पादयितुं शक्यते। तदेव प्रत्यभिज्ञानवत् संस्कारेन्द्रियाभ्यां विशिष्टधी सम्भवात्। तत्र तदुपरि शङ्का, सोऽयम् इत्याकारकप्रत्यभिज्ञापि न एकं ज्ञानं, सः इति स्मरणरूपं ज्ञानम्, अयमिति प्रत्यक्षरूपं ज्ञानमिति ज्ञानद्वयमेव तत्रापि विशिष्टज्ञानं नास्ति इति चेत्, यदि प्रतिभिज्ञापि ज्ञानद्वयं न तु एकं ज्ञानमित्युच्यते तर्हि अभेदोच्छेदः। सः अयमिति तत्ताविशिष्टस्य इदन्तविशिष्टस्य च अभेदः गृह्यते। यदि ज्ञानद्वयं भवेत् तत्ताविशिष्टस्य इदन्तविशिष्टस्य च अभेदः कथं भवेत्? अभेदः प्रतिविज्ञयैव साधनीयो भवति। एकया प्रतिविज्ञया एव तत्ताविशिष्ट इदन्तविशिष्टयोः अभेदः सिद्ध्यति। यदि ज्ञानद्वयम् अङ्गीक्रियते तर्हि ज्ञानद्वयविषययोः अभेदः कथं भवेत्? अयं घटः इति एकं ज्ञानम्, अयं पटः इति एकं ज्ञानं, तद्विषययोः यथा अभेदो न भवति, तद्वत् ज्ञानद्वयविषययोः अभेदो न स्यात्। अतः प्रतिविज्ञारूपम् एकं ज्ञानं यदि स्वीक्रियते तदानीमेव अभेदः सिद्ध्यते। तथा च एकं ज्ञानमिति यदि स्वीक्रियते तर्हि संस्कारेन्द्रियाभ्यां प्रतिविज्ञा जायते इति वक्तव्यं। तद्वत् सुप्तो रजतभ्रमोऽपि संस्कारेन्द्रियाभ्यां जायते। न च एकविषयत्वेन तयोः परस्पर सहकारिता नामविशिष्टनामिप्रत्यक्षे तत्तांशे च तदभावात् गौरवाच्च। इदानीं संस्कार इन्द्रिययोः एकविषयकत्वेन परस्परं सहकारिता इदानीं प्रतिविज्ञास्थले तावत् तद्विशेषिक तत्प्रकारक संस्कार सहकारेण तद्विशेषिक तत्प्रकारक प्रत्यक्षम् इन्द्रियं जनयति। अत्र सोऽयं देवदत्तः इत्यत्र तत्तायाः इदन्तस्य च आश्रयः देवदत्तः एक एव। एवञ्च विशेष्यभूतः देवदत्तः एकः, तत्र विशेषणं तु भिन्नं, तत्ता विशेषणम् इदन्तं भिन्नम्। अत्र विशेषणभेदे सत्यपि विशेष्यस्य एकत्वात् सः इत्यनेन तत्ता विशिष्टः दत्तः सः इत्यनेन उल्लिख्यते। तदंशे संस्कारः कारणम्।
पूर्वानुभवजनितः संस्कारः कारणं पूर्वं तद्देश तत्कालवृत्तितया देवदत्तः गृहीतः अतः तत्ताविशिष्टदेवदत्तविशेषिकसंस्कारः तादृशसंस्कारसहकृतम् इन्द्रियं देवदत्तविशेषिक तत्ता इदन्तोप्रकारक अनुभवं जनयति तत्र विशेष्यस्य एकत्वात् अत्र संस्कारसहकृत इन्द्रियेण अनेकधर्मविशिष्ट एकविशेषिक ज्ञानं प्रतिविज्ञारूपं भवितुमर्हति इदं रटितमिति भ्रमस्थले तु इदन्त्वाश्रयः शुक्तिः रटितत्वाश्रयः रटितमिति विशेष्यभेदः वर्तते तथा च रटितविशेषिकरटितत्वप्रकारकसंस्कारः पूर्वं रटिते एव रटितत्वम् अनेन अनुभूतं तथा च रटितविशेषिकरटितत्वप्रकारकसंस्कारात् शुक्तिविशेषिकरटितत्वप्रकारकप्रत्यक्षं कथं भवितुमर्हति अतः प्रतिविज्ञायाः भ्रमस्य च वैलक्षण्यमस्ति इत्याशयेन शङ्का न च एकविषयत्वेन नाम एकविशेष्यकत्वेन तयोः संस्कारेन्द्रियोः परस्परसहकारिता भवितुमर्हति प्रकृते तु तथा नास्ति इति शङ्का तत्र समाधानं वदति नामविशिष्टनामिप्रत्यक्षे तत्तांशे च तदभावात् गौरवाच्च इदानीम् अयं देवदत्तः इत्याकारकं प्रत्यक्षम् अत्र देवदत्तः इति नामधेयं देवदत्तनामकः अयमित्यर्थः अत्र देवदत्तनामविशिष्ट देवदत्तविषयकप्रत्यक्षमस्ति किल तादृशप्रत्यक्षे तावत् समानविशेषिकसंस्काराभावात् सोऽयं देवदत्तः इत्यत्र देवदत्तः यद्यपि विशेष्यो भवति देवदत्त इति नाम अस्ति किल अतः नामविशेषिकसंस्कारः नास्ति नामविशेषिकसंस्काराभावात् नामिप्रत्यक्षे नाम नामविशिष्ट नामवत् पुरुषप्रत्यक्षे तत्र नामांशे संस्कारः नास्ति तत्र सोऽयं देवदत्तः इत्यत्र सः तद्देश तत्कालवर्ती देवदत्तः देवदत्तनामकः इत्यर्थः इदं तु चाक्षुषप्रत्यक्षम् इति अङ्गीक्रियते अस्मिन् चाक्षुषप्रत्यक्षे तत्तांशे यद्यपि संस्कारः सहकारी तत्ताविशिष्टदेवदत्तविषयकसंस्कारः वर्तते परन्तु देवदत्तरूपं यत् नाम वर्तते तादृशनामांशे सन्निकर्षो नास्ति किल शब्दः नाम शब्दः शब्देन साकं चक्षुरिन्द्रियसन्निकर्षो नास्ति अतः चक्षुरिन्द्रियसन्निकर्षाभावेपि नामात्मकः शब्दः कथं प्रत्यक्षे भासते संस्कारादिति वक्तुं न शक्यते संस्कारस्य नामविषये अभावात् एवमेव तत्ता प्रतिविज्ञा तत्ताविषयकसंस्कारेपि तत्तांशे च तदभावात् समानविशेषिकसंस्कारविरहात् तत्ताप्रकारकसंस्कारे एव वर्तते अतः तत्ताविशेषिकसंस्कारो नास्ति अतः समानविशेषिकसंस्कार अभावेपि यथा तत्तांशः भासते एवं नामांशे संस्काराभावेपि यथा नामांशः भासते तद्वत् प्रकृतेपि विशेष्यांशे संस्काराभावेपि रजतत्वस्य भानं भवितुमर्हति इति न च अतिप्रसङ्गः भेदाग्रहस्यापि तद्धेतुत्वात् अतिप्रसङ्गो नाम सत्यविभेदग्रहे संस्कारेन्द्रियाभ्यां
विशिष्टभ्रमः भवतु इति शङ्कायां तत्र इति शङ्कायां समाधानं वदति भेदाग्रहस्यापि तद्धेतुत्वादिति। शुक्तो इदं रहितम् इत्याकारकं यत् विशिष्टज्ञानम् इदमर्थविशेषिक रहितत्वप्रकारकं ज्ञानं तादृशज्ञानं भेदग्रहकालेपि भवतु इति किल शङ्का कृता। इदं न रटितमिति भेदग्रहकालेपि इदं रटितमिति बुद्धिः भवतु इति शङ्का कृता। तत्र इदं रटितमित्याकारकविशिष्टबुद्धिं प्रति भेदाग्रहोऽपि कारणम्। इदमर्थे पूर्ववर्तिवस्तुनि रजतभेदाग्रहोऽपि कारणमिति स्वीक्रियते। एवञ्च इन्द्रियं संस्कारः रटितत्वविषयकः संस्कारः पूर्ववर्तिनि पदार्थे रटितभेदाग्रहः एतत् तृतीयं मिलित्वा इदं रटितमित्याकारकं विशिष्टप्रत्यक्षम् उत्पादयति इति अभिप्रायः। अतः प्रतिविज्ञायाः एकत्वेपि तत्तांशेन साक्षात्कारित्वं तत्र इन्द्रियासन्निकर्षात् तज्ज्ञानजन्यत्वाच्च। तदुपरि काचन शङ्का क्रियते, भवता प्रतिविज्ञादृष्टान्तेन इदं रटितमिति ज्ञानस्य प्रत्यक्षत्वम् उपपादितं। प्रतिविज्ञा यथा वा तत्ताविषयकसंस्कारात् चक्षुरिन्द्रियसन्निकर्षाच्च प्रतिविज्ञात्मकं प्रत्यक्षं यथा जायते तद्वत् रटितत्वविषयकसंस्कारसहकृतात् इन्द्रियसन्निकर्षात् इदं रटितमिति भ्रमः जायते इति भवता उक्तं। तत्र प्रतिविज्ञादृष्टान्तः प्रकृते न सङ्गच्छते। कुतः? प्रतिविज्ञात्मकं ज्ञानं यद्यपि एकमेव ज्ञानमिति स्वीकुर्मः तथापि तत्ता इदन्ता उभयं विषयः। तत्तांशे प्रतिविज्ञायाः साक्षात्कारित्वं नास्ति, इदन्तांशे एव साक्षात्कारित्वं वर्तते। तत्तांशे इन्द्रियसन्निकर्षाभावात्, अतः तत्तांशे स्मृतित्वम् इदन्तांशे साक्षात्कारित्वं प्रतिविज्ञायामस्ति। इदं रटितमिति भ्रमे तु भवता समग्रस्य भ्रमस्य साक्षात्कारित्वं स्वीक्रियते। अत्र विषये प्रतिविज्ञा कथं दृष्टान्तः भवेत्? अपि च ज्ञानाकरणज्ञानमेव प्रत्यक्षम् इति स्वीक्रियते। इदानीम् इदं रटितमित्याकारकं ज्ञानं रजतस्मरणरूपज्ञानकरणकं भवति। अतः रजतस्मरणरूपज्ञानकरणकत्वात् ज्ञानाकरणकत्वं नास्ति। एवमेव प्रतिविज्ञायामपि तत्तांशे तत्ता स्मरणं करणमस्ति। अतः तत्ता स्मरणरूपज्ञानजन्यत्वात् ज्ञानाकरणकज्ञानत्वरूपं प्रत्यक्षत्वं तत्तांशे प्रतिविज्ञायां नास्ति। अतः प्रकृतेपि ज्ञानकरणकत्वात् कथं वा प्रत्यक्षत्वं भवितुमर्हति इति शङ्का। किन्तु स्मृतित्वं तत्तांशे स्मृतित्वमेव वर्तते। पूर्ववृत्त्यभेदांशे च साक्षात्वं प्रतिविज्ञायां तत्ताविशिष्टे पूर्ववृत्त्यभेदः भासते। अत्र पूर्ववृत्त्यभेदांशे सन्निकर्षसत्वात् साक्षात्कारत्वं वर्तते। तत्तांशे तु स्मरणजन्यत्वात् स्मृतित्वमेव वर्तते। तर्हि प्रतिविज्ञायां धर्मद्वयं यदि अङ्गीक्रियते, स्मृतित्वम् अनुभूतित्वम् इति धर्मद्वयम् अङ्गीक्रियते चेत् साङ्कर्यं भवेत् किल इति शङ्का। स्मृतित्वाभाववति अयं घटः इत्याकारकज्ञाने अनुभूतित्वं वर्तते। अनुभूतित्वाभाववति स्मरणे स्मृतित्वमस्ति। अनयोः द्वयोरपि धर्मयोः प्रतिविज्ञायां समावेशात् साङ्कर्यं भवति। अतः कथं वा जातिद्वयं स्मृतित्व अनुभूतित्वरूपजातिद्वयं प्रतिविज्ञायां कथं भवेत् इति शङ्का। तत्र समाधानम् उच्यते, स्मृतित्वम् अनुभूतित्वं च न जातिः। यदि जातिर्भवेत् तदानीमेव साङ्कर्यं दोषः। उपाधिसाङ्कर्यं तु दोषाय न भवति। अथवा स्मृतित्वं ज्ञाने तत्तावच्छेदेन वर्तते।
अनुभूतित्वम् इदं त्वावच्छेदेन वर्तते। अतः एकावच्छेदेन एकत्र जातिद्वयसमावेशे एव सङ्करः इत्युच्यते। अत्र तु अवच्छेदकभेदेन द्वयोः धर्मयोः सद्भावात् न साङ्कर्यम् इति एकं समाधानम्। अतः न जाते अव्याप्यवृत्तिर्वा नाम किञ्चिदवच्छेदेन स्मृतित्वं किञ्चिदवच्छेदेन प्रत्यक्षत्वम् इति अव्याप्यवृत्तित्वं द्वयोः अङ्गीक्रियते। तथा च प्रतिविज्ञादृष्टान्तेन इदं रटितमिति भ्रमस्य साक्षात्कारित्वं कथं भवितुमर्हति इति शङ्का। तत्र वदति तर्हि संस्कारात् असन्निकृष्टमपि भासते इति तवापि अनुमतं। प्रतिविज्ञायां तावत् तत्तांशस्य इन्द्रिय असन्निकृष्टत्वेपि संस्कारवशात् भानम् अङ्गीक्रियते। एवञ्च संस्कारात् असन्निकृष्टमपि ज्ञाने भासते इति यदि अङ्गीक्रियते तर्हि अत्रापि इदं रटितमिति भ्रमेपि रटितत्वविषयकसंस्कारवशात् असन्निकृष्टस्यापि रटितत्वस्य भानमस्तु का क्षितिः इति। तथा च तवैव रीत्या त्वदुक्तरीत्यैव प्रतिविज्ञानवत् इदं रटितमिति एकं ज्ञानमस्तु तत्सामग्रीसत्वात् रटितत्वभानसामग्री स्मरणं पूर्ववर्तिभानसामग्री चक्षुस्सन्निकर्षः। अतः सामग्रीसत्वात् प्रतिविज्ञानवत् इदं रटितम् इति एकमेव ज्ञानमस्तु नाम। तर्हि इदं रटितमिति अस्माभिः प्रतिविज्ञायां तत्तांशे स्मृतित्वं पूर्ववर्त्यंशे साक्षात्कारित्वम् अङ्गीक्रियते। तद्वत् इदं रटितमिति भ्रमे भवता स्मृतित्वं साक्षात्कारत्वमिति धर्मद्वयम् अङ्गीक्रियते वा इति शङ्कायां तत्र वदति तथा नास्ति। प्रतिविज्ञादृष्टान्तः किमर्थं प्रदर्शितः इत्युक्ते असन्निकृष्टस्यापि प्रत्यक्षे भानं भवति इति एतदंशे दृष्टान्ततया प्रतिविज्ञा प्रदर्शिता। परन्तु इदं रटितमिति ज्ञाने तु असन्निकृष्टस्यापि रटितस्य इन्द्रिय असन्निकृष्टस्यापि रटितस्य भानमस्ति इति स्वीक्रियते। परन्तु समग्रमपि ज्ञानं प्रत्यक्षमेव। मम तु इन्द्रियजन्यत्वात् मम मते प्रतिविज्ञायां वा इदं रटितमित्याकारकभ्रमे वा इन्द्रियं कारणमस्ति। इन्द्रियादेव पूर्ववर्त्यंशे वा भवतु अन्यत्र वा भवतु। एवञ्च इन्द्रियजन्यत्वम् अङ्गीक्रियते। अतः इन्द्रियजन्यत्वात् प्रतिविज्ञा इदं रटितम् इति उभयमपि साक्षात्कार्यं भवति। अंशे साक्षात्कारित्वम् अंशे स्मृतित्वमिति नास्माभिरङ्गीक्रियते। यदि अङ्गीक्रियेत तर्हि जातिद्वयम् एकत्र अङ्गीकरणं भवेत्। अतः जातिद्वयम् अस्माभिः यतः नाङ्गीक्रियते तस्मात् उभयत्र साक्षात्कारित्वमेव। प्रतिविज्ञायाम् इदं रटितमिति उभयत्रापि साक्षात्कारित्वमेव अङ्गीक्रियते। अथवा उभयत्र इत्यस्य पूर्ववर्त्यंशे रटितत्वांशे एवं पूर्ववर्त्यंशे तत्त्वांशे च साक्षात्कारित्वमेव अङ्गीक्रियते। ननु यो यस्साक्षात्कारः स तदिन्द्रियसन्निकर्षजन्यः न च रजते सैः अस्ति इति चेत् कश्चन नियमः अस्माभिः घटादिप्रत्यक्षे दृष्टः। घटादिविषयकः साक्षात्कारः इन्द्रियसन्निकर्षात् जायते। घटस्य इन्द्रियस्य च सन्निकर्षात् जायते। अतः तद्विषयकसाक्षात्कारं प्रति तदन्योगिक इन्द्रियसन्निकर्षज्ञानं कारणमिति कार्यकारणभावः घटादिसाक्षात्कारे दृष्टः। प्रकृते इदं रटितमिति ज्ञाने रजतविषयकः साक्षात्कारः यदि अङ्गीक्रियते तर्हि रजते इन्द्रियसन्निकर्षः आवश्यकः। रजते तु इन्द्रियसन्निकर्षो नास्ति। अतः कथं साक्षात्कारे रटितं विषयी भवेत् इति चेत् न। प्रतिविज्ञायाः इन्द्रियजन्यतया साक्षात्कारित्वेन तत्तायां नाम्नि च व्यभिचारात् तद्विषयकसाक्षात्कारः
तदनियोगिक इन्द्रियसन्निकर्षजन्यः इति व्याप्तिः नास्ति व्यभिचारात्। यदा प्रतिविज्ञायां तत्ताविषयकः प्रतिविज्ञा तत्ताविषयकसाक्षात्काररूपा भवति, परन्तु तत्तायाम् इन्द्रियसन्निकर्षो नास्ति। अतः इन्द्रियसन्निकर्षं विनापि तत्ताविषयकप्रतिविज्ञारूपसाक्षात्कारः जायते। एवं देवदत्तः इति देवदत्तनामविषयेपि सन्निकर्षो नास्ति। तथापि देवदत्तं प्रति विशेषणतया प्रतिविज्ञायां भासते। अतः तत्तायां नाम्नि च सन्निकर्षाभावेपि यथा वा तद्विषये प्रत्यक्षत्वम् अङ्गीक्रियते इन्द्रियजन्यत्वात्, तथैव प्रकृतेपि इदं रजतमिति ज्ञानस्य इन्द्रियजन्यत्वात् रजतांशे सन्निकर्षो नापेक्षितः, इन्द्रियसन्निकर्षो नापेक्षितः, सः नियमो नास्ति इति तात्पर्यम्।